संवत्सरो गदाधरो महापुरुषो मार्जयतात्। ओम येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण भावमान्यः पुनल्तुम प्राजापत्यो पवित्रो शतोऽध्यापको हिरण्मयमो तेन ब्रह्मविदो वयो भूतं ब्रह्म पुनेमहे सुनीते सहमा सोमस्तस्यावरुणः समीक्ष्य यमो राजा प्रवृणामि पुनातु जातवेदा मूर्जयन्त्या पुनातु చెప్పండి इति एतेभ्यः श्रीवैष्णवेभ्यः नाना गोत्रेभ्यः नाना नामभ्यः स्वस्ति वासुदेव पुण्याः वाचन मंत्र जप दक्षिणाः मम यजमानस्य मनसिः उत्साहः अपरिमित हिरण्यं तुभ्यमहं संप्रदते न मम ततः स्त्रमन्त्रं सर्वसंभाराधेंश्च प्रोक्षयेत्। ओम अथ महागणाधिपति ध्यानं कुर्यात्। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वागुंसस्तनूभिः व्यसेम देवहितं यदायुः। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकरो रक्तवासजं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्टाद्यो प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवदुताय श्रीवरदमूर्तये नमो नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। महागणाधिपति ध्यानं समर्पयामि आवाहयामि। ततः दुर्गाध्यानं समाधिवेदः सनः परिषदति दुर्गानि विश्वानावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णां तमग्राज्वलर्घ्य प्रचोदयात्। అమ్మవారిని ధ్యానం చేసుకొని అక్కడ పుష్పాలను సమర్పించండి. ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। पार्वती परमेश्वरमावाहयामि। सपीतवस्त्रं सरसीरुहे क्षणं दहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजं विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमस्वत्तु शेषशैलशिखामणे। श्री अलर्मेल मंगा पद्मावती गोदा समेत श्री कलयुग प्रत्यक्ष दैव श्री श्रीनिवास स्वामी दिव्य परब्रह्मणे नमः। ध्यानं समर्पयामि आवाहयामि। महालक्ष्मी ओम भगवन्नारायणाभिमदानुरूप स्वरूप रूप गुणविभव ऐश्वर्यशीलाद्यनवधिकातिशया असंज्ञेय कल्याण गुणगणा पद्मवनालया भगवते श्रियं नित्यानपायिनीं निरवध्या देवदेव दिव्यमहिषे अखिल जगन्मातरम् अस्मन्मातरम् शरण्य शरण्या अनन्य शरणः शरणमहं प्रपद्ये। ध्यानं समर्पयामि।